ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಬುಧವಾರದ ಈ ದಿನ ನಾವು ಶ್ರೀ ಗಣಪತಿ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ನಲ್ವತ್ತ ಎಂಟು ದಿನಗಳ ಕಾಲ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಸಂಕಷ್ಟಗಳು ಬರದೇ ಇರುವ ಹಾಗೆ ಈ ಮಂತ್ರ ನೋಡಿಕೊಳ್ಳುತ್ತದೆ ಆಪತ್ತುಗಳು ನಾಶವಾಗುತ್ತವೆ ಸುಖ ಸಂತೋಷ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ಕೋಪವು ಕಡಿಮೆಯಾಗಿ ಶಾಂತಿ ಲಭಿಸುತ್ತದೆ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ನಿಮಗೆ ಆಗಾಗ ಬಿಕ್ಕಳಿಕೆ ಬರುವ ಸಮಸ್ಯೆ ಇದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ಆರು ಏಲಕ್ಕಿ ಸಿಪ್ಪೆಯನ್ನು ತೆಗೆದುಕೊಂಡು ಅದನ್ನು ಎರಡು ಲೋಟ ನೀರಿಗೆ ಹಾಕಿ ಚೆನ್ನಾಗಿ ಬಿಸಿ ಮಾಡಿ ಒಂದು ಲೋಟಕ್ಕೆ ಇಳಿಸಿ ಕಷಾಯವನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ ನಂತರ ಈ ಒಂದು ಲೋಟ ಕಷಾಯಕ್ಕೆ ಒಂದು ಲೋಟ ನೀರನ್ನು ಹಾಕಿ ಸೇವಿಸಿ ಈ ರೀತಿ ಮಾಡುವುದರಿಂದ ಮನಸ್ಸು ಶಾಂತವಾಗಿರುತ್ತದೆ ಮತ್ತು ಬಿಕ್ಕಳಿಕೆಯೂ ಕೂಡ ನಿಲ್ಲುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಜೈ ಗಣಪತಿ ದೇವರೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ ಓ ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उत् उचिष्टगणपतये नमः ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् उशिश्चगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ गं ॐ उत् उशिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं श्रीं क्लीं ग्लौ लौं गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौलौं गं ॐ उचिष्टगणपतये नमः ॐ ग्लौलौ गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं लौं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं ग्लौ लुं ॐ उत् उचिष्जगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं लुं गम् ॐ उत् उचिष्जगणपतये नमः लौं गम् ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ लौं गम् ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ लौं गम् ॐ उत् उशिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उत् गणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उत् गणपतये नमः ओ ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ गं ॐ उत् उशिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उत् उचिषगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ गं ॐ उत् नमः ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् उशिष्टगणपतये नमः ौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं लौं गम् ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ लौं गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ लौं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौलौं गम् ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उत् नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौलुं गम् ॐ उचिष्टगणपतये नमः ॐ ऐ ग्लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं gam ॐ उत् उचिष्टगणपतये नमः Om ऐं ह्रीं क्लीं ग्लौं gam ॐ उत् उचिष्टगणपतये नमः Om ऐं श्रीं क्लीं ग्लौ लौं गम् ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ लौं गम् ॐ उत् नमः ओ गम् ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ लुं गम् ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं लुं गम् ॐ उच्छिष्टगणपतये नमः ॐ ऐ ग्लौं गम् ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं लौं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं श्रीं क्लीं ग्लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं श्रीं ग्लौं गम् ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं ग्लौ लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उत् उचिषगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उत् उचिषगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् नमः ग्लौं गम् ॐ उत् नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उत् नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उत् नमः ॐ ऐं श्रीं क्लीं ग्लौं गम् ॐ उत् नमः ॐ ऐं श्रीं क्लीं ग्लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौलौं गम् ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ लौं गम् ॐ उत् उशिष्टगणपतये नमः ॐ ऐ ग्लौं गम् ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उत् नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौलूं गम् ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् उशिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् उशिष्टगणपतये नमः ॐ ऐं ह्रीं ् क्लीं ग्लौं गं ॐ उत् नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् नमः ॐ ऐं श्रीं क्लीं ग्लौ लौं गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौलौं गं ॐ उचिष्टगणपतये नमः ओ गं ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐ ग्लौ लुं गम् ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं लुं गम् ॐ उच्छिष्टगणपतये नमः ॐ ऐ ग्लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उच्छिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गम् ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं लुं गम् ॐ उत् नमः ॐ ऐं ह्रीं क्लीं ग्लौं लुं गम् ॐ उत् नमः ॐ ऐं ह्रीं क्लीं ग्लौ Gam. गं ॐ उत् Namaha. नमः ॐ ऐं ह्रीं क्लीं Gam. लौं गं ॐ Namaha. नमः ऐं ह्रीं क्लीं ग्लौ गम् ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौ गम् ॐ उत् उचिष्टगणपतये नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् नमः ॐ ऐं ह्रीं क्लीं ग्लौं गं ॐ उत् नमः ॐ ीं ह्रीं क्लीं ग्लौ गं ॐ उत् नमः ॐ ऐं ह्रीं क्लीं ग्लौ गं ॐ उत् नमः